ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिपन्तोष्टूयमानोऽप्यगुणो विभुर्जयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र सर्वादौ अस्माभिः अम्बाम्बगोभूमिसव्यापदित्रि इत्यादिसूत्रम् अस्य सूत्रस्य अवशिष्टानि सर्वाणि उदाहरणानि क्रमशः तत्र अम्बष्ठ आम्बष्ठ गोष्ठ भूमिष्ठ इत्यादीनि दृष्टानि। तत्र उक्तं च मूले इतः ऊर्ध्वं कर्मणि सुपिति द्वयमपि अनुवर्तते इति। ततः तत्र अकर्मकेषु सुपि इत्यस्य सम्बन्धः कर्मणि इत्येतस्य तु न, कुतः असम्भवात् इति व्याख्यायां पठितमेव। तदनन्तरं तुन्दशोकयोः परिमृजापनुदोः इति सूत्रम् अस्माभिः पठितम्। तुन्दशोकयोः कर्मणोः उपपदयोः आभ्यां नाम परिमृजापनुदोः परिमृजापनुद्भ्यां कप्रत्ययः भवति इति उक्तम्। आलस्य सुखाहरणयोरिति वक्तव्यमिति तत्र अर्थविधायकं वार्तिकं विशिष्टं पठितं। तुन्दं परिमार्ष्टीति तुन्दपरिमृजः अलसः इति उदाहरणं दृष्टं। शोकापनुदः सुखस्य हर्ता इति सुखस्याहर्ता इति उदाहरणान्तरं च दृष्टम्। आलस्यात् भिन्नार्थे तु कर्मण्यण एव भवति, अतः तुन्दपरिमार्जः इति उदाहरणं भवति इति पठितं। ततः यश्च संसारासारत्वोपदेशेन शोकम् अपनुदति सः शोकापनोदः इत्युक्तम्। ततः कप्रकरणे मूलविभुजादिभ्य उपसङ्ख्यानम् इति वार्तिकं पठितं। मूलानि विभुजति मूलविभुजोरथः इति उदाहरणं साधितम्। आकृतिगणः अयं भवति कृत्वा महीध्रः कुध्रः गिलति इति गिलः इत्यादयः प्रयोगाः अपि अत्र सिद्ध्यन्ति। ततः प्रेदाज्ञः इति सूत्रं पठितं। दारूपात् जानातेः च प्रोपसृष्टात् कर्मण्युपपदे कः स्यात् अणः अपवादः एषः इति च पठितं। सर्वप्रदः प्रतिप्रज्ञः इति उदाहरणद्वयमत्र दृष्टं। ततः अनुपसर्गे इत्युक्तेः प्राद् अन्यस्मिन् सुपिनकः, अतः गोसम्प्रदायः इति उदाहरणं तत्र दृष्टं। ततः समिख्यः इति उदाहरणं दृष्टं। नाम कर्मण्युपपदे सति समोपसर्गपूर्वकात् ख्या नाम चक्षुङ् इत्यस्य स्थाने ख्या इति आदेशः भवति, तादृशात् कप्रत्ययः भवति इति पठितं। गोसङ्ख्यः इति च उदाहरणं तत्र अस्माभिः साधितं। ततः गापोष्टक् इति सूत्रं पठितम्। अनुपसृष्टाभ्यां गा अपि च पा गै अपि च पा इति आभ्यां टक् प्रत्ययः भवति कर्मण्युपपदे इति सूत्रस्य अर्थः दृष्टः। सामगः सामगी टकः टित्वस्य सामगी इत्यादौ प्रयोजनं दृष्टम्। उपसर्गे तु सामसङ्गायः इति पठितं। ततः पिबते सुराशीध्वोरितवाच्यम् इति अर्थविधायकं सूत्रं दृष्टं। वार्तिकमिदं पठितं। सुरापि शीधुपि इति उदाहरणद्वयं साधितम्। अन्यत्र क्षीरपा ब्राह्मणी सुरां पाति रक्षतीति सुरापा इत्यादीनि उदाहरणानि नाम दलकृत्यानि अथवा इमानि प्रत्युदाहरणानि अपि अत्र दृष्टानि। ततः
अग्रे सूत्रं पठितं हरतेरनुद्यमनेच् अनुद्यमने अर्थे गम्यमाने हृ धातोः अच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। अंशं हरतीति अंशहारः इति उदाहरणं तत्र साधितम्। अनुद्यमने किं भारहारः इति कुम्भकारवत् कर्मण्यणि भारहारः इत्यपि प्रयोगः तत्र सिद्ध्यति इति पठितं। नाम उद्यमार्थे नाम अनुद्यमार्थाभावे प्रकृते अच् प्रत्ययो न भवति इति भावः इति पठितम्। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः अस्माभिः पठिताः। पिबतेरिति वार्तिकमिदं पाधातोः सुराशीध्वोरुपपदयोः टक् स्यादित्यर्थः। क्षीरपेति क्षीरं पिबतीत्यर्थे सुराशीध्वोरन्यतरत्वाभावात् आतोनुपसर्गे कः इति कप्रत्यये टाप्। पातिरक्षतीति पारक्षणे इति लुग्विकरणस्य पिबतीग्रहणेन अग्रहणमिति भावः। हरतेरनुद्यमनेच् अनुद्यमने विद्यमानात् कर्मण्युपपदे अजित्यर्थः। उद्यमनम् उद्ग्रहणम् अंशं हर इति अंशस्य स्वीकर्तेत्यर्थः। भारहार इति भारम् उद्गृह्णातीत्यर्थः इति तत्र एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयं सप्तमः पाठः अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्यास्य प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य अग्रिमः अष्टमः पाठः आरब्धः भवति। अत्र हरतेरनुद्यमनेच् इति सूत्रे अग्रे वार्तिकं किञ्चन पठ्यते, तत् पठनीयमस्ति। तत्र व्याख्याता कथयति ग्रहेरुपसङ्ख्यानं। समग्रं वार्तिकं वयं मूले पठामः। तत्र वार्तिकमित्थं वर्तते। शक्तिलाङ्गलाङ्कुशतोमरयष्टिघटघटी धनुषु ग्रहेरुपसङ्ख्यानम्। एवं खलु। वार्तिके शक्तिलाङ्गलाङ्कुश तोमरघटयष्टिघटघटी धनुषु इति सप्तम्यन्तं सप्तमी विभक्तेः बहुवचनान्तम् इदम् एकं पदं भवति। ग्रहेः इति पञ्चम्यन्तं पदं भवति। उपसङ्ख्यानम् इति प्रथमान्तं भवति। शक्तिः लाङ्गलम् अङ्कुशः तोमरः यष्टिः घटः घटी धनुः एतेषाम् अष्टानां प्रकृते इतरेतरयोगद्वन्द्वसमासः भवति। नाम एषु उपपदेषु सत्सु ग्रह उपादाने इति धातोः अच् प्रत्ययस्य उपसङ्ख्यानं कर्तव्यं। नाम अच् प्रत्ययः विधेयः इति भावः। केवल हृधातोरेव अच् प्रत्ययः न पर्याप्तः। वार्तिकमत्र पठितमिति भावः। व्याख्याता कथयति अच् प्रत्ययस्येति शेषः नाम उपसङ्ख्यानम्। अग्रे कथयति ग्रह उपादाने अदुपदः। अयं धातुः अदुपदः वर्तते। श्नाविकरणः अस्माभिः पूर्वं पठितः। क्वचित् गृहेरिति तु कृतसम्प्रसारणस्य इकानिर्देशः। नाम पाठे वार्तिकपाठे इति भावः। गृहेः इत्यपि दृश्यते, परन्तु प्रकृते तु ग्रहेः इति अस्ति। सम्यक् उदाह्रियते। तत्र शक्तिग्रहः शक्तिं गृह्णाति। व्याख्याता कथयति अकित्वान्न सम्प्रसारणमिति न सम्प्रसारणं। ग्रहधातोः कप्रत्ययः विहितश्चेत् कित्वाभावात् सम्प्रसारणं न भवति। यतः अच् प्रत्ययः न किति परतः तु ग्रहिज्यावैविदुष्टि इत्यनेन सम्प्रसारणं दुर्वारं, परन्तु प्रकृतिसम्प्रसारणनिमित्तमेव नास्ति, तर्हि सम्प्रसारणं भवितुं नार्हति इत्यर्थः। सम्यक्। लाङ्गलग्रहः
लाङ्गलं गृह्णाति इति लाङ्गलग्रहः, लाङ्गलः दण्डविषयः तदेव कथ्यते। अङ्कुशग्रहः इत्याद्यप्युदाहार्यम् अन्येपि शब्दाः सन्ति खलु वार्तिके। अग्रिमशब्दः कः? अङ्कुशशब्दः। तर्हि अङ्कुशं गृह्णाति अङ्कुशग्रहः, तोमरं गृह्णाति तोमरग्रहः, आयुधविशेषः भवति तोमरः। यष्टिं गृह्णाति यष्टिग्रहः, घटं गृह्णाति घटग्रहः, घटीं गृह्णाति घटीग्रहः, धनुः गृह्णाति धनुर्ग्रहः खलु। धनुषु इति अन्येषु उपपदेषु सत्सु अपि उदाहरणेषु नास्ति विशेषः इति कृत्वा मूले अन्यानि उदाहरणानि नोक्तानि इति भावः। एवं खलु। इति एतद्वार्तिकगतः विशेषः। अग्रे वार्तिकं पठनीयं। व्याख्याता इङ्गितं करोति सूत्रे चेति। मूले उच्यते खलु सूत्रे च धार्येऽर्थे। व्याख्याता कथयति इदं वार्तिकमस्ति भोः इति कथयति। एवं खलु। सूत्रे सप्तम्यन्तं च अव्ययपदं, धार्ये सप्तम्यन्तम्, अर्थे सप्तम्यन्तं। वार्तिकस्य अर्थं कथयति व्याख्याता। किं कथयति? सूत्रे कर्मण्युपपदे धारणार्थकात् ग्रहधातोः अजित्यर्थः। एवं खलु। किमुदाह्रियते? सूत्रग्रहः। सूत्रं गृह्णाति नाम सूत्रं धरति अथवा धारयते इति सूत्रग्रहः। एवं खलु। नाम यज्ञोपवीतस्य धारणं करोति यः सः सूत्रग्रहः इत्युच्यते। एवं खलु। अग्रे किं कथयति? मूले यस्तु सूत्रं केवलम् उपादत्ते नाम केवलं ग्रहणं करोति न तु धारयति तत्राणेव सूत्रग्राहः इति। सम्यक्। नास्ति विशेषः। केन अण कर्मण्यण इत्यनेन इति भावः इति। तत्र उपधः वृद्धिः भवति अणि सति इति तावानेव विशेषः। समीचीनम्। अग्रे किं कथयति इत्यपि पश्यामः। तत्र आम् वयसि च इति सूत्रमस्ति मूले व्याख्यायां च। वयस इति सकारान्तस्य नपुंसकलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचने वयसि इति पदं भवति। च इति तु अव्ययपदं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति सुपिस्थः इत्यतः सुपि कर्मण्यण इत्यतः कर्मणि हरतेरनुद्यमने इत्यतः हरतेः अच् इति अपि ततः अनुवर्तते। धातोः प्रत्ययः परश्चेते च अत्र सम्बध्यन्ते। अग्रे उच्यते नाम मूले सूत्रार्थः नोक्तः, व्याख्यात्र सूत्रार्थः उच्यमानः अस्ति। कर्मण्युपपदे वयसि प्रथमे हरतेरजित्यर्थः। क्षन्तव्य वयसि गम्ये नाम वयसः विषयः गम्यमानः स्यात्। हरतेः हृधातोः अच् इति प्रत्ययो भवति इति भावः। सम्यक् इत्यस्ति। तत्र अग्रे कथयति ननु हरतेरनुद्यमने च इत्येव सिद्धे किमर्थम् इत्यतः आह उद्यमनार्थम् इति मूलोक्तम्। उद्यमनार्थं सूत्रम् उद्यमनं किम् इति सर्वं पूर्वमुक्तम्। कवचहरः कुमारः इत्यस्ति। कवचस्य हरणं करोति यः कुमारः सः कवचहरः कुमारः। तर्हि कवच उपपदे सति कर्मण्युपपदे सति हृधातोः अयम् अच् प्रत्ययः भवति। तत्र प्रकृते वयोर्थः गम्यमानः वर्तते।
न कुमार इति शब्दप्रयोगकारणात् प्रकृते कुमारवयः गम्यमानं वर्तते इति भावः। तदेव उद्यमनार्थम् इदं सूत्रम् इति एतावानेव विशेषः अत्र। वयोर्थः अपि अस्ति इत्यपि अवधेयम्। अग्रे मूले व्याख्यायां च सूत्रं दृश्यते आङ्गिताच्छील्ये। आङ् इति सप्तम्यन्तं भवति। तच्चासौ शीलं च तच्छीलं। तच्छीलस्य भावः ताच्छील्यं श्यया सिद्ध्यति, स च तद्धितेषु पठितः श्यञ् भावार्थकः। सूत्रार्थः स्पष्ट एव इति कृत्वा मूले न दृश्यते। व्याख्याता तु कथयति आङ् पूर्वकात् हरतेः नाम प्रकृते सुपिस्तः इत्यतः सुपि कर्मण्यण् इत्यतः कर्मणि हरतेरनुद्यमने चित्यतः हरतेः अच् धातोः प्रत्ययपरश्च इत्येते अनुवर्तन्ते। अतः कथयति आङ् पूर्वात् हरतेः नाम आङ् उपसर्गपूर्वकात् ह्रीय हृ इति धातोः कर्मण्युपपदे अच् स्यात् ताच्छील्ये गम्ये। ताच्छील्यं तत्स्वभावता। पुष्पाहर इति मूले उक्तं खलु पुष्पाण्याहरति तच्छीलः। पुष्पाहरः नाम पुष्पाणाम् आहरणम् इति स्वभावयुक्तः कश्चन जनविशेषः सः पुष्पाहरः। व्याख्याता तदेव कथयति पुष्पाहरणे फलानपेक्षमेव स्वाभाविकी प्रवृत्तिः अस्य इत्यर्थः। पुष्पाहरणे फल अनपेक्षम् एव स्वाभाविकी प्रवृत्तिः अस्य नाम क्षन्तव्यः पुष्पाहरणे फलानपेक्षमेव नाम पुष्पाणाम् एव आनयनम् आहरणं नाम आनयनार्थः अत्र ग्राह्यः। तादृश स्वाभाविकप्रवृत्तियुक्तः जनः यः सः पुष्पाहरः इत्युच्यते। अत्र पुष्प इति कर्मण्युपपदे सति आङ्-उपसर्गपूर्वकात् हृ धातोः अच् प्रत्ययः भवति इति भावः। एवं खलु व्याख्यातुः पङ्क्तौ पुष्पाहरणे फलानपेक्षम् इति यद् द्वितीयान्तता प्रयुक्ता तद् क्रियाविशेषणं वा इति भाति। फलस्य अनपेक्षयैव स्वाभाविकी प्रवृत्तिः अस्य पुष्पाहरणे केवले भवति तादृशः जनविशेषः पुष्पाहरः इत्युच्यते इति भावः। इति एतत् सूत्रगतः विशेषः। अत्र प्रत्युदाहरणम् उच्यते ताच्छील्ये किं भारहारः। अत्र ताच्छीलार्थः नास्ति इति कृत्वा कर्मण्येव भारं हरति इति भारहारः कर्मण्यणेव प्रकृते भवति इति भावः। सम्यक्। ततः अग्रिमं सूत्रम् अधुना पठामः। मूले व्याख्यायां च सूत्रं दृश्यते अर्हः। सुपिस्थः इत्यतः सुपि कर्मण्यण् इत्यतः कर्मणि हरतेरनुद्यमने इत्यतः हरतेः अच् इति च अनुवर्तते। अपि च धातोः प्रत्ययः परश्च एतत् सर्वं लभ्यते। मूले सूत्रार्थः द्रष्टव्यः। अर्हतेः अच् स्यात्। अर्हः इति पञ्चमी एकवचनमेव अस्तु। अर्हतेः अच् स्यात् कर्मणि उपपदे सति। कथयति अणोपवादः। मूले व्याख्यातः अणोपवाद इति कथयति यद्यपि अणि अचि च पूजार्हरूपे न विशेषः अदुपदत्वाभावेन वृद्धेः अप्रसक्तेः तथापि स्त्रियाम् अण्णन्तत्वे ङीप् स्यात् तन्निवृत्तये अज् विधिः तदाह पूजार्हा इति उदाह्रियते खलु। पूजार्हा ब्राह्मणी पूजाम् अर्हति इति
कृत्वा एषा ब्राह्मणी पूजार्हा वर्तते। अन्यथा अण एव यदि स्यात् तर्हि तु अण्णन्तलक्षणे ङीपि सति पूजार्ही ब्राह्मणी इति अनिष्टं रूपं भवति स्म इति भावः। सम्यक्। अतः पूजार्हा ब्राह्मणी, पूजार्हा इति स्त्रियां, पुल्लिङ्गे तु क्लेशः एव नास्ति, पुल्लिङ्गे तु पूजार्हा इति भवत्येव, अणि अपि अचि अपि, परन्तु न्याय्यत्वात् अजेव तत्र विधेयः, पुंसि अपि अजेव विधेयः, न तु अण इति भावः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रे अत्र पश्यामः। अग्रे व्याख्याता कथयति स्तम्भकर्णयोः मूलं प्रति इङ्गितं करोति। मूले सूत्रं पश्यामः। स्तम्भकर्णयोरमिजपोः इत्यस्ति। स्तम्भकर्णयोः इति सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति। रमिजपोः इति षष्ठी विभक्तेः द्विवचनान्तं, प्रायः पञ्चम्यर्थे षष्ठी एषा अपि। स्तम्भश्च कर्णश्च स्तम्भकर्णं तयोः स्तम्भकर्णयोः, रमिश्च जप्च रमिजपौ तयोः रमिजपोः। सम्यक्। प्रकृते व्याख्याता कथयति रमजप अनयोः अकर्मकत्वात् कर्मणीति न सम्बध्यते, नाम कर्मण्यण् इत्यतः कर्मणीति अत्र नानुवर्तते इति भावः। सुपिस्थः इत्यतः सुपि, हरतेरनुद्यमनेच् इत्यतः हरतेः अच्, नैव, हरतेरनुद्यमनेच् इत्यतः प्रकृते अच्, धातोः प्रत्ययः परश्च एतेषाञ्च अत्र लाभः भवति, नाम अनुवृत्तीनां प्रवृत्तिः अत्र भवति इति भावः। व्याख्याता कथयति जपेः शब्दोच्चारणार्थकत्वात् धात्वर्थेनोपसंग्रहात् अकर्मकत्वं बोध्यं, नाम उभयोरपि अत्र अकर्मकत्वं स्वीक्रियमाणं वर्तते इति भावः। एवं खलु। स्तम्भशब्दस्य अर्थं कथयति दर्भादितृणनिचयः स्तम्भः, नाम दर्भादितृणसमूहविशेषः स्तम्भः इति अत्र विवक्षितः वर्तते इति भावः। उदाह्रियते। ततः पूर्वं वार्तिकम् अत्र अस्ति, तत् पठनीयं। सूचकः, तत्र व्याख्यात्रा सूचकः इत्युक्तं, तद्विषये तु पश्चात् पश्यामः, मूले पश्यामः। तत्र हस्तिसूचकयोरिति वक्तव्यम्। तत्र क्रमशः हस्त्यर्थे सूचकार्थे च प्रकृते, नाम स्तम्भं स्तम्भ उपपदे, स्तम्भ इति कर्मण्युपपदे रमधातोः अच् प्रत्ययः हस्त्यर्थे गम्यमाने, कर्ण इति उपपदे सति जपधातोः अच् प्रत्ययः सूचकार्थे गम्यमाने भवति इति भावः। समीचीनम् इति वार्तिकेन अत्र अर्थनियमनं क्रियते। तत्र उदाहरणं पश्यामः। स्तम्भे रमते, स्तम्भे रमो हस्ति इति। एवं खलु। तत्र स्तम्भे इति सप्तम्यन्ते उपपदे, ओ सत्यं, कर्मणि इति तु नात्र अनुवर्तते खलु, एवं किल। अतः तद् मया मध्ये क्वचित् पङ्क्तौ यदुक्तं तत् परिष्करणीयं, यतः अकर्मकत्वात् प्रकृते तन्न सम्भवति इत्युक्तं खलु। अतः स्तम्भे रमते इति स्तम्भ इति अधिकरणे उपपदे सति रमधातोः अच् प्रत्ययः, स्तम्भ रम आ, स्तम्भ ङी रम आ, अत्र स्तम्भे रम इति प्रयोगः वर्तते।
तत्र सप्तम्याः अलुकन् स्मारयति तत्पुरुषे कृतिबहुलम् इति हलदन्तात् सप्तम्याः संज्ञायाम् इति वाङेरलुक् अलुक् इति भावः। तदिदं सूत्रद्वयम् अलुक् प्रपञ्चने विस्तरेण अस्माभिः सुपठितमेव। एवं खलु। स्तम्भे रमः कः हस्तिनः विशेषणमिदं भवति इति भावः। अग्रे करणे जपः सूचकः इत्यस्ति। करणे जपति इति विग्रहे सति कर्ण उपपदे सति जपधातोः अच प्रत्यये करणे जपः इति रूपं सिद्धं भवति। व्याख्याता कथयति सूचकः पिशुनः हस्तिसूचकयोः किं स्तम्भे रन्ता गौः करणे जपिता गुरुः मशको वा। नाम हस्तिसूचकार्थः यदि न भवति तर्हि तत्र हस्तिसूचकार्थः यदि अर्थः न भवति तर्हि तत्र अयं प्रत्ययः न भवति इति भावः। तत्र समासः एव न भवति इति कथयन् अस्ति एषः। नाम वाक्यत्वेनैव प्रयोक्तव्यमिति व्याख्याता प्रतिपादयन्निव लक्ष्यते अत्र। स्तम्भे रन्ता गौः कर्णे जपिता गुरुः अथवा मशको वा इति भावः। सूचकः पिशुनः इत्युक्तमेव। नाम यः पैशुन्यं करोति तादृशाय कर्णे जपः इति उच्यते। सम्यक् इति एतावान् विशेषः एतद्धातुगतः भवति। इदानीम् अत्र अग्रिमं सूत्रं पठामः। व्याख्याता मूलं प्रति इङ्गितं करोति। शमिधातोः मूले पश्यामश्चेत् शमिधातोः संज्ञायाम् इति सूत्रं भवति। अत्र शमि इति सप्तम्यन्तं पदं भवति। धातोः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। संज्ञायाम् इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं पदं भवति। तत्र सुपिस्थः इत्यतः सुपि हरतेरनुद्यमने चित्यतः अच् धातोः प्रत्ययः परश्च एतत् सर्वम् अनुवर्तते। व्याख्याता कथयति शमिति सप्तम्यन्तं शमिति सुखार्थकम् अव्ययं शम् इति मकारान्तं सुखार्थकम् अव्ययम्। तस्मिन्नुपपदे धातोः अच् स्यात् संज्ञायाम् इति सूत्रस्य अर्थः उक्तः। एवं खलु। उदाह्रियते शम्भवः शंवदः शं भवति इति शम्भवः। शमिति अव्ययम् आन्तं। शं वदति इति संवदः। शमिधातोः संज्ञामिति अच् प्रत्ययः उभयत्रापि ज्ञेयः। भूधातोः गुणः भवति अवादेशे च शम्भव अशम्भव विभक्तिकार्ये कृते शम्भवः इति सिद्ध्यति। शम् उपपदे सति वद धातोः अचि सति संवद अच् प्रत्ययादिकं कृते संवदः इति च रूपं तत्र सिद्धं भवति इति भावः। समीचीनम्। अग्रे उच्यते ननु धातुग्रहणं व्यर्थम्। मूले उच्यमानम् अस्ति। पूर्वपक्षः उपस्थाप्यमानः अस्ति। शमे संज्ञायाम् इत्येव उच्यते। धातुग्रहणं कुतः कथयति न च रमिजपोः अननुवृत्त्यर्थं तदिति वाच्यं। नाम रमिजपोः अनुवृत्तिः न स्यात् एतदर्थं धातुग्रहणं प्रकृते कर्तव्यम् इति न वक्तव्यं। कुतः अस्वरितत्वादेव तदनुवृत्तिसिद्धेरित्यत आह। नाम अस्वरितत्वादेव तयोः प्रकृते अननुवर्तनं सिद्धं भवति खलु। नाम अनुवृत्तिः न भवति खलु इत्यत आह। अतः कथयति किं कथयति पुनर्धातुग्रहणं। मूले पश्यन्तु पुनर्धातुग्रहणं बाधकविषयेऽपि प्रवृत्त्यर्थम्।
नाम क्वचित् बाधकविषये अपि प्रवृत्तिम् अर्हति, पुनः बाधकविषये अपि पुनः धातुग्रहणं प्रकृते अस्ति इति भावः। अग्रे व्याख्याता कथयति क्रियों हेतुताच्छील्यानुलोमेषु इति टप् प्रत्ययः अच् प्रत्ययबाधकः वक्ष्यते, तद्बाधनार्थमिति भावः इत्यर्थः, एवं खलु। अग्रे वक्ष्यते, परन्तु तस्यापि बाधनाय सः अपवादः प्रकृते न प्रवर्तेत, तदर्थं प्रकृते धातुग्रहणं कृतं वर्तते। पुनः धातुग्रहणं बाधकविषये प्रवृत्त्यर्थं, नाम बाधकविषये सत्यपि अचः एव प्रवृत्त्यर्थं भवति इति भावः। शम् इति उपपदं यदि तर्हि क्रियों हेतुताच्छील्यानुलोमेषु इति खलु तत्सूत्रम्, इत्यनेन टप् प्रत्ययः प्राप्तः अपि एतेन बाध्यते। तर्हि किम् उदाह्रियते? तद् क्रियों हेत्वादिषु टो मा भूत् नाम टप् प्रत्ययः न भवेत् इति, केन? तदेव क्रियों हेतुताच्छील्यानुलोमेषु इत्यनेन टप् प्रत्ययः न भवेत् इति भावः। अजेव भवतु यदि शम् उपपदं तर्हि। शङ्करा नाम परिव्राजिका तच्छीला इति। तत्र शं करोति इति विवक्षायां शम् उपपदत्वात् कृ धातोः क्रियों हेतुताच्छील्यानुलोमेषु ताच्छील्यानुलोमेषु अर्थेषु गम्यमानेष्वपि प्रकृते टप् प्रत्ययः न भवति, अपि तु अच् प्रत्ययः एव भवति यदि शम् इति उपपदम् अस्ति। अतः शङ्करा नाम परिव्राजिका तच्छीला, अतः शङ्करा इत्येव भवति, अन्यथा टप् प्रत्ययः सति शङ्करी इति भवति स्म इति भावः। सम्यक् इति अयं कश्चन विशेषः अत्रत्यः भवति। अतः क्रियों हेतुताच्छील्यानुलोमेषु इत्यादि सूत्रपठनवेलायां शम्युपपदे अयं सिद्धान्तः तत्र अस्माभिः नूनमेव स्मर्तव्यः। अग्रे कथयति, अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। अधिकरणे मूले पश्यामश्चेत् अधिकरणे शेतेः, अधिकरणे इति सप्तम्यन्तं भवति, शेतेः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। स्थिपानिर्देशः वर्तते शींशयन् इति धातोः। सुपिस्थः इत्यतः सुपित्यनुवर्तते, हरतैरनुद्यमने इत्यतः अचित्यनुवर्तते, धातोः प्रत्ययः परश्च इति च अत्र लभ्यते। अधिकरणे इत्युक्तं खलु, अतः कर्मणि इति नानुवर्तते। व्याख्याता कथयति, सूत्रार्थं कथयति। सुबन्ते अधिकरणवाचिन्युपपदे शीङ् धातोः अच् स्यात् इत्यर्थः, एवं खलु। किमुदाह्रियते? खे शेते खषयः, अधिकरणं वर्तते सुबन्तम् उपपदं प्रकृते सप्तम्यन्तम्, अतः तस्मिन् उपपदे शीङ् धातोः अच् प्रत्ययः, अचि सति गुणः भवति। शे अ अयादेश शय्य अ ख शय्य अ ख शय विभक्तिकार्ये कृते खषयः इति रूपं तत्र सिद्धं भवति। ततः अग्रे उच्यते, वार्तिकमत्र वर्तते। व्याख्याता कथयति पार्श्वादिषु इति, मूले पश्यामः पार्श्वादिषूपसङ्ख्यानम् इति। तत्र पार्श्वादिषु उपपदेषु सत्स्वपि शीङ् धातोः अच् प्रत्ययस्य उपसङ्ख्यानं कर्तव्यं। व्याख्याता कथयति अत्र अधिकरणवाचिनीति न सम्बध्यते, एवं खलु। अन्यथा अधिकरणविषयोपि स्यात् तर्हि तेनैव खलु सूत्रेणैव खलु सिद्धिः भवति स्म, वार्तिकस्य का वा अपेक्षा। तद्ध्वनयन्नुदाहरति पार्श्वाभ्यामिति मूले उदाहरणं दृष्टते। पार्श्वाभ्यां शेते पार्श्वशयः इति, नाम
पार्श्वद्वयम् एकं वामपार्श्वभागः भवति दक्षिणपार्श्वभागः भवति एवं रीत्या रात्रौ परिवर्त्य शयनं कुर्मः खलु। अतो पार्श्वद्वयेनापि यः शयनं करोति सः पार्श्वशयः पार्श्व इति करणभूतात् उपपदात् परतः शीङ् धातोः अच् प्रत्यये पार्श्वशयः इति रूपं सिद्धं भवति। एवं खलु। उदरेण शयते उदरशयः एवं किल। उदरस्य आलम्बनविशेषं स्वीकृत्य यः शयनं करोति सः ततः पूर्वमस्ति खलु पृष्ठशयः पृष्ठेन शयते इति पृष्ठशयनं पृष्ठस्य आलम्बनं स्वीकृत्य यः शयनं करोति सः पृष्ठशयः उदरेण शयते इति उदरशयः। तर्हि अत्र पार्श्वादिषु एतेषां शब्दानाम् अन्तर्भावः क्रियते अतः एषु शब्देषु सत्सु तत्र इत्थम् उदाहरणानि साध्यन्ते। सम्यक् इति एतद्वार्तिकगतः विशेषः। अग्रे वार्तिकं पठामः। उत्तानादिषु कर्तृषु व्याख्यात्रापि पठितमस्ति। उत्तानादिषु कर्तृष्विति कथिति वार्तिकमिदं कः अर्थः वार्तिकस्य इति चेत् कथयति उत्तानादिशब्देषु कर्तृवाचिषु उपपदेषु शीङः अजित्यर्थः। सम्यक् किमुदाह्रियते उदाह्रियते उत्तानः शेते उत्तानशयः। अत्र उपपदं कर्तृभूतमेव वर्तते अतः उत्तानः यः शयते सः उत्तानशयः भवति इति भावः। सम्यक् आदिशब्देन अन्येपि अत्र शब्दाः गृहीतुं शक्यन्ते। आनन्दितः शयते आनन्दितशयः प्रयोगः तु द्रष्टव्यः। अग्रे च कथयन्नस्ति किम् अवमूर्धशयः इति। एवं खलु। कथयति अग्रे अवनतः मूर्धा मूले मूले अवनतः मूर्धा यस्य सः अवमूर्धा। तत्र अवमूर्धा शेते इति विग्रहः कर्तव्यः। यथा कर्तृषु उपपदेषु इत्युक्तं खलु अवमूर्धा शेते इति अवमूर्धशयः अवमूर्धन् इति शब्दः खलु नकारलोपः न लोपः प्रादिगान्तस्य इत्यनेन भवति इति भावः। एवम् अधोमुखः शेते अधोमुखशयः अवमूर्धा अवमूर्धशयः इत्येतस्य अर्थः उक्तः वर्तते अधोमुखः शेते इत्यर्थः इति अर्थः भवति। तर्हि अधोमुखशब्दोऽपि स्वीकर्तुं शक्यते खलु आदिशब्दग्रहणात्। अधोमुखशयः इत्यपि उदाहरणं स्यादेव। एवं खलु इति कानिचन उदाहरणानि अत्र कर्तृषु उत्तानादिषु कर्तृषु अत्र उदाहृतानि। सम्यक् अग्रे वार्तिकं व्याख्याता कथ्यते गिराविति वार्तिकमिदं मूले वार्तिकं द्रष्टव्यं। किम् अस्ति गिरौडस्थन्दसि इत्यस्ति। सम्यक् कोऽर्थः अग्रे कथ्यते गिरावुपपदे शीङो डप्रत्ययः इत्यर्थः। नाम गिरिरिति उपपदं यदि भवति तदा शीङ् धातोः डप्रत्ययो भवति खलु। कथयति अधिकरणे शेते इत्यचोपवादः। एवं खलु। तत्र गिरिशः इति उदाह्रियते। व्याख्याता कथयति नमो गिरिशाय च शिपिविष्टाय च वेदे आयातीदम् इति कथयति शीङो डप्रत्यये डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः इति। एवं खलु। गिरि शेते तर्हि गिरि उपपद गिरौ शेते गिरि इति अधिकरणे उपपदे सति गिरि शी डित्तुसामर्थ्यात् भस्यापि टेर्लोपः इति न्यायेन शी इत्यत्र यः ईकारः तस्य लोपः भवति। गिरिश् गिरिशा विभक्तिकारे कृते गिरिशः इति
तत्र उदाहरणं सिद्धं भवति इति भावः। सम्यक् व्याख्याता कथयति, यद्यपि वैदिकप्रक्रियायामेव इदं व्याख्येयं, तथापि लोके डप् प्रत्ययस्य न प्रवृत्तिः, किन्तु अजेव इति प्रदर्शनार्थं तद्व्याख्यानम् इति अभिप्रेत्य लोके अच् प्रत्ययम् उदाहरति गिरिशय इति। लोके गिरिशयः, वेदे एव गिरिशः इति, लोके तु गिरिशय, गिरौ शेते इति गिरिशयः इति। एवं खलु। अग्रे कथयति कथमिति, मूले पश्यन्तु। कथं तर्हि गिरिशम् उपचचार प्रत्यहंसा सुकेशी इति। नामिति लोके अयं प्रयोगः कथं दृश्यते भोः काव्यादिषु। तर्हि कथयति, व्याख्याता कथयति, लोके डप् प्रत्यय असम्भवादिभावः समाधत्ते गिरिरस्यास्ति इत्यादि। मूले पश्यामः। गिरिः अस्य अस्ति इति विग्रहे लोमादित्वात् छः, लोमादिपामादिभ्यः शने लचः इति तद्धितेषु पठितं खलु अस्माभिः। अतः लोमादित्वात् प्रकृते शप् प्रत्यये सति गिरिशशब्दः, गिरिशम् उपचचार इति शब्दः प्रकारान्तरेण अत्र साधयितुं शक्यः इति विशेषः अत्र उक्तः। सम्यक्। एतत् सूत्रगतः एतावानेव विशेषः प्रकृते भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र मूले व्याख्यायाञ्च अग्रे सूत्रं वर्तते चरेष्टः इति। चरेः इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं। टः इति तु प्रथमान्तं भवति। सम्यक्। तत्र धातोः प्रत्ययः परश्च सुपिस्थः इत्यतः सुपि, अधिकरणे शेतेः इत्यतः शेतेः, नैव, अधिकरणे शेते इत्यतः अधिकरणे इत्येतस्य अनुवर्तनं भवति। सम्यक्। व्याख्याता कथयति ट इति छेदः अधिकरणे उपपदे इति शेषः, अधिकरणे शेतेः इत्यतः तदनुवृत्तेरिति भावः। अधिकरणे उपपदे सति चरधातोः टप् प्रत्ययः कर्तृर्थे भवति इति भावः। कुरुचर इति मूले अस्ति, कुरुचरः, कुरुचरी, कुरुचरिति व्याख्याता कथयति कुरुचरति इति विग्रहः। तस्य टित्वात् स्त्रीलिङ्गे टिदन्तलक्षणङीपि सति कुरुचरी इति रूपं सिद्धं भवति। अग्रे किं कथयति व्याख्याता, न च अकर्मकधातुभिर्योगे इति कर्मत्वं शङ्क्यं। तस्य वैकल्पिकतायाः तत्रैव प्रपञ्चितत्वात्, नाम तत्तु विकल्पेन भवति इति। तत्र अत्रत्यमपि भाष्यं प्रमाणं भवति इति भावः। अस्तु, भाष्ये तथा विवेचनम् अथवा उदाहरणं दृश्यते, अतः वैकल्पिकत्वं तस्य अकर्मकधातुभिर्योगे इति कर्मणः विधाने वैकल्पिकत्वम् अवगन्तव्यम्। कुरूञ्चरति इत्यपि भवति पक्षे इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति भिक्षासेना। मूले पश्यामश्चेत् भिक्षासेनादायेषु च इति वर्तते। भिक्षासेनादायेषु इति सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। भिक्षा च सेना च आदायश्च, भिक्षासेनादायाः तेषु, भिक्षासेनादायेषु। सम्यक्। प्रकृते चरेष्टः इति अनुवर्तते, सुपिस्थः इत्यतः सुपि इति अनुवर्तते, धातोः प्रत्ययः परश्च एतत् च सर्वं लभ्यते। सूत्रार्थः मूले नोक्तः, अतः व्याख्याता
कथयन्नस्ति। कथयति भिक्षासेना आदाय येषु च उपपदेषु चरेष्टः स्यात्, चरधातोः टप् प्रत्ययः भवति इत्युच्यते। तर्हि भिक्षाञ्चरति मूले अस्ति खलु, भिक्षाञ्चरति इति भिक्षाचरः, भिक्षा उपपदे सति चरधातोः टप् प्रत्यये अस्ति भिक्षाचरः। सेनाञ्चरति इति सेनाचरः एवं वा? सत्यं, सेनाञ्चरति इति सेनाञ्चरः। उपपदसमासः सर्वत्र भवति इति वयं जानीमः एव। अग्रे किमस्ति? आदायति ल्यवन्तम् इति कथयति। आदाय चरति इति आदायचरः, न किमपि स्वीकृत्य चरति, गच्छति, चरगति भक्षणयोः इति धातुः भवति खलु। इति आदायचरः, सर्वत्र येषु उपपदेषु सत्सु चरधातोः टप् प्रत्ययः। स्त्रीलिङ्गपक्षे तु भिक्षाचरी, सेनाचरी, आदायचरी इत्यादयः अन्येपि प्रयोगाः अत्र अवगन्तव्याः। अग्रे कथयति, व्याख्याता किं कथयति पश्यामः। भिक्षाञ्चरति, चरतिरत्र चरणपूर्वके आर्जने वर्तते। ओहो, चरणेन भिक्षाम् आर्जयति इत्यर्थः। सेनाचरति, सेनां प्रापयति इत्यर्थः। ल्यवन्तमिति अत्र व्याख्यानमेव शरणम्। आदाय चरति, लब्धं द्रव्यं गृहीत्वा चरति इत्यर्थः। अस्तु, कथमिति मूले द्रष्टव्यं। किमुक्तं? कथं प्रेक्ष्य स्थितान् सहचरीम् इति, वा न वा? कथयति अधिकरणे भिक्षासेनादायेषु उपपदेषु च विहितस्य टप्रत्ययस्य सह पूर्वाच्चरेः असम्भवादिति भावः। वस्तुतः उदाहरणेषु अधिकरणार्थः तु अस्माभिः न दृष्टः, वा न वा? अपि च तत्र भिक्षासेना आदाय येषु उपपदेषु चरेष्टः स्यात् इत्येव अर्थः उक्तः, अधिकरणे इति नोक्तं खलु। अपि च कर्मरूपाणि एव, कर्मभूतानि एव उपपदानि तत्र अस्माभिः दृष्टानि। अतः व्याख्यात्रा अधिकरणे इति यदुच्यमानं वर्तते तत्तु चिन्त्यं। कथयति अधिकरणे भिक्षासेनादायेषु उपपदेषु च विहितस्य टप् प्रत्ययस्य सः पूर्वात् चरेरसम्भवात् इति आह इति कथयन् अस्ति एषः। अस्तु, कथयति समाधत्ते पचादिष्विति, मूले उक्तं खलु किं? पचादिषु चरडिति भावः। तत्र पचादिषु चरट् इति पाठसामर्थ्यात्, नाम प्रकृते सः इति उपपदे सति चरट् इति स्वीकर्तव्यः धातुः पचादिषु पठितत्वात्। तस्य टिदन्तत्वात् प्रकृते भवत्येव। व्याख्याता कथयति यद्यपि भिक्षाचर इत्यादौ पचाद्यचिरूपसिद्धिः, तथापि नित्योपपद समासार्थम् अजविधानम् इत्याहुः इति। नित्यतया उपपदसमासार्थम् अत्र अज् प्रत्ययविधानं कृतं वर्तते इति कथयन्ति केचन जनाः। अस्तु, तर्हि एवञ्च सहचरी, सहचरति इत्येतस्मिन् अर्थे सहचरी इति अपि अत्र नन्दीग्रहीपचादिभ्यो लुणिने च इत्यत्र चरट् इति धातुं स्वीकृत्य, टितं स्वीकृत्य, अतः चरट् इति शब्दविशेषं प्रकृते स्वीकृत्य तस्य टिदन्तत्वात् टिल्लक्षणे ङीपि च इदम् उदाहरणमत्र साधितम् इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। व्याख्याता कथयति पुरोग्रतः, मूले पश्यामः पुरोग्रतोऽग्रेषु सर्तेः इत्यस्ति। सूत्रे तत्र पुरः
पुरोग्रतोऽग्रेषु इति सप्तम्यन्तं प्रथमं पदं भवति। सर्तेः इति च सृ गतौ इति धातोः ष्टिपा निर्देशः भवति। पञ्चम्यन्तम् इदं पदं भवति सर्तेः इति। तत्र पुरश्च अग्रतश्च एवं खलु। अग्रे च पुरोग्रतो पुरो पुरो पुरोग्रतोऽग्रयः तेषु पुरोग्रतोऽग्रेषु अग्रेति एदन्तत्वमत्र स्वीकर्तव्यं। चरेष्टाः इत्यतः टः अनुवर्तते। धातोः प्रत्ययः परश्च इति च अनुवर्तते। व्याख्याता सूत्रार्थं कथयन्नस्ति। पुरस् अग्रतस् अग्रे येषु उपपदेषु सर्तेः टः स्यादित्यर्थः। एवं खलु इति सूत्रस्य अर्थः। उदाहरणं पुरःसरः पुरः सरति। पुरस् इति उपपदे सति सृगतौ धातोः टप्रत्यये सति गुणः भवति पुरःसरः। स्त्रियां तु तर्हि पुरःसरी इति स्यात्। एवम् अग्रतः सरति इत्यत्र पुरः इति अव्ययं भवति सकारान्तम्। अग्रतः इत्यपि तस् प्रत्ययान्तम् अव्ययं भवति। अग्रतः सरः अग्रे सरति अग्रतः सरः अत्र तदेव टप्रत्यये परतः गुणः भवति धातोः तावदेव। अग्रे आम् मूले कथयति अग्रम् अग्रेण अग्रे वा सरति इति अग्रे सरः। अग्रं सरति इति वा अग्रेण सरति इति वा अग्रे वा सरति इति अग्रे सरः इति भवति इति भावः। नाम त्रिधापि विग्रहे कृते कथं वा अग्रे सरः इति लभ्यते। अग्रे इति सप्तमी कथम् इति चेत् तदेव कथयति अग्रे। व्याख्याता अपि कथयन्नस्ति अग्रे सर इति। ननु समासावयवत्वात् सुबोलुकि अग्रसर इति स्यात् इत्यतः सूत्रे मूले पश्यन्तु। सूत्रे अग्रे इति एदन्तत्वमपि निपात्यते एवं खलु। अतः सूत्रे एदन्तत्वं वर्तते अग्रे इति। तस्य तत्र एदन्तत्वेन एव पाठः ज्ञेयः। अग्रे कथयति कथमिति। कथं तर्हि यूयं तदग्रसरगवर्तिकृष्णसारम् इति। पुनः पठामि। गर्वित इति अस्ति अत्र। कथं तर्हि यूथं तदग्रसरगर्वितकृष्णसारम् इति नाम इति काव्यप्रयोगः भवति। अत्र अग्रसर इति प्रयोगः कथं दृश्यते कथयति समाधत्ते बाहुलकादिति कथयति बाहुलकादिति हरदत्तः इति। तत्र कृतो बहुलम् इति सिद्धान्तः पठितः खलु पूर्वमस्माभिः। कृत्यलुटो बहुलं प्रकृते योगविभागद्वारा बहुलम् इति क्रियते यदि तर्हि कृतप्रत्ययाः ये सन्ति तेपि बहुलं प्रवर्तन्ते इति खलु उच्यन्ते। तर्हि बहुलप्रवृत्त्या तु क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचित् विभाषा क्वचिदन्यदेव प्रकृते अग्र इति उपपदपदे उपपदे सृधातोः अचप्रत्यये सति क्षन्तव्यं टप्रत्यये सति अन्यदपि किमपि भवति। किं भवति तत्र एदन्तत्वनिपातः यः कृतः सः न भवति। नाम लुक् भवत्येव इति भावः। अथवा एदन्तत्वस्य अनिपातोऽपि क्वचित् भवति इति भावः। अतः तदग्रसरगर्वितकृष्णसारमित्यत्र अग्रसर इति प्रयोगः अपि सिद्धः भवति इति हरदत्तेन काचित् अत्र युक्तिः प्रयोगस्य साधनाय प्रदर्शिता वर्तते इति भावः। एवं खलु।
इति एतत् सूत्रगतः कश्चन विशेषः भवति। अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते पूर्वे कर्तरि इति। तत्र पूर्वे इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। कर्तरि इत्यपि सप्तम्यन्तं पदं भवति। चरेष्टः इत्यतः ष्टः, पुरोग्रतोग्रेषु सर्तेः इत्यतः सर्तेः, सुपिस्तः इत्यतः सुपि, धातोः प्रत्ययः परश्च एते च अनुवर्तयः अत्र लभ्यन्ते। सम्यक् व्याख्याता किं कथयति? आम्, कर्तृशब्दः कर्तृवाचिनि गौणः तदाह कर्तृवाचिनीति सूत्रार्थः पठनीयः। कर्तृवाचिनि पूर्वशब्दे उपपदे, पूर्वशब्दः उपपदभूतः अपेक्षितः, स च कर्तृवाचकः स्यात्। तादृशे उपपदे सति सृधातोः नाम सर्तेष्टस्य सृधातोः टप्रत्ययः भवति इति भावः। एवं खलु? उदाह्रियते पूर्वः सरति इति पूर्वसरः। एवं खलु? पूर्वः अत्र कश्चन कर्ता, यः अपरापेक्षया पूर्वः वर्तते, सः सरति पूर्वसरः। कर्तरी किं पूर्वं देशं सरति इति पूर्वसारः प्रकृतकर्म अस्ति। पूर्वशब्दः कर्मभूतः वर्तते देशस्य विशेषणत्वेन, अतः प्रकृते तु कर्मण्येन एव भवति इति भावः। पूर्वसारः इति एतत् सूत्रगतः विशेषः अत्र भवति। समीचीनम्। अग्रिमं सूत्रं पठामः। व्याख्याता कथयति क्रियों हेतु, मूले पश्यामश्चेत् क्रियों हेतुताच्छील्यानुलोम्येषु इति सूत्रं वर्तते। क्रियः इति पञ्चम्यन्तं पदं भवति। हेतुताच्छील्यानुलोम्येषु इति सप्तम्यन्तं, सप्तमीविभक्तेः बहुवचनान्तं पदं भवति। सम्यक्। हेतुश्च ताच्छील्यञ्च आनुलोम्यञ्च, हेतुताच्छील्यानुलोम्यानि तेषु हेतुताच्छील्यानुलोम्येषु। एवं खलु? चरेष्टः इत्यतः ष्टः इत्यनुवर्तते, धातोः प्रत्ययः परश्च इति च अत्र लभ्यते। व्याख्याता कथयति हेतुः कारणम्, आनुलोम्यम् आराध्य चित्तानुवर्तनम्, आराध्यस्य चित्तानुवर्तनम्, आराध्ये चित्तस्य अनुवर्तनम् उदाहरणे स्फुटीभविष्यति। अग्रे कथयति द्योत्येष्विति, मूले सूत्रार्थः द्रष्टव्यः। एषु द्योत्येषु, एषु नाम केषु द्योत्येषु? हेतुताच्छील्यानुलोम्येषु अर्थेषु द्योत्येषु करोतेष्टस्य कृधातोः टप्रत्ययः भवति इति भावः। इति सूत्रस्य अर्थः। व्याख्याता कथयति कर्तुरेव प्रत्ययवाच्यत्वादिति भावः। नाम कर्तुरेव प्रत्ययवाच्यत्वात्, नाम कर्तुः एव प्रत्ययवाच्यत्वं प्रकृते भवति इति भावः। उदाहरणे स्फुटीभविष्यति। अग्रे कथयति हेत्वादिषूपपदेषु इति तु नार्थः, कुतः? व्याख्यानात्। एवं खलु? व्याख्यानञ्च प्रयोगशरणं, प्रयोगं वीक्ष्य प्रयोगं लक्ष्यीकृत्य च भवति इति भावः। कथयति कर्मण्युपपदे इत्यपि द्रष्टव्यम्। एवं खलु? कुप्वोः इति जिह्वामूल्यमाशङ्क्याः अतः कृकमि, अस्तु तत्तु उदाहरणे विशेषः अग्रे उच्यते। किमस्ति उदाहरणं? यशः करी इति। कः अत्र विग्रहः इति चेत् यशः करोति इति यशः करी, अतएव व्याख्यात्र उक्तं खलु कर्मण्युपपदे इति।
प्रकृते तदेव कुपोः कफौ च इत्यनेन जिह्वामूल्यं प्राप्तं, परन्तु अतः कृगमिकंसकुम्भ पात्रकुशाकर्णीष्वनव्ययस्य इत्यनेन सूत्रेण प्रकृते सकारः एव भवति, परन्तु जिह्वामूलीयत्वं न भवति। अतः यशस्करी इति सिद्ध्यति इति भावः। यशस्करी विद्या, विद्या यशो हेतुः, नाम यशसः कृते हेतुः भवति इति भावः, कारणं भवति इति भावः। श्राद्धकरः वचनकरः इति अस्ति, व्याख्याता वदति श्राद्धक्रियाशीलः इत्यर्थः, प्रकृते ताच्छील्यार्थः वर्तते। वचनकरः अत्र आनुलोम्यार्थः वर्तते, कथं गुरुवादिवचनानुवर्तयतीत्यर्थः। श्राद्धकरः इत्यत्र श्राद्धं करोति तच्छीलं, नाम श्राद्धस्य करणं यस्य स्वभावः शीलं वर्तते, श्राद्धकरः। वचनकर वचनं करोति इति नाम गुर्वादिवचनानुवर्ती इत्यर्थः, नाम गुरुवादिनां गुरु आदिशब्देन तत्र मातृपितॄणामपि ग्रहणं कर्तव्यं, तेषां वचनम् अनुवर्तयति सः। इमानि उदाहरणानि अत्र भवन्ति। श्राद्धकर इत्यत्र स्त्रियां श्राद्धकरी, वचनकर इत्यत्र स्त्रियां वचनकरी इत्यादयः प्रयोगाः भवन्ति। एतत् सूत्रगतः एतावानेव विशेषः भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावदत्रैव संह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चरणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अष्टम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।